శ్రీమాత్రే నమ పంచశతి నాలుగవ శతకం కటాక్షశతకంలోని యాభై ఒకటవ శ్లోకం నుండి అరవయవ శ్లోకం వరకు శుకమివ ప్రకటం దణిక్యకుండలరుచిం మమతా విరోధీ श्रुत्यन्तसीमनिरतः सुतरां च कास्ति कामाक्षितावकटाक्षयतीश्वरोऽसौ पाषाण एव हरिनीलमणिर्दिनेषु प्रम्लानताम् कुबलयं प्रकटीकरोति नैमित्तिको जलदमे च किमातततस्ते कामाक्षिशून्यमुपमानमपाङ्गलक्ष्म्याः श्रृङ्गारविभ्रमवती सुतरां सलज्जा नासाग्रमोक्तिकरुचाकृतमन्दहास श्यामा कटाक्षसुषमातवयुक्तमेतत् का कामाक्षि चुम्बति दिगम्बरवक्त्रबिम्बम् नीलोत्पलेन मधुपेन च दृष्टिपातः कामाक्षितुल्य इति ते कथमा शैत्येन निन्दति यदन्वहमिन्दुपादान् पाथोरुहेण यदसौ कलहायते च ओष्ठप्रभापटलविद्रुममुद्रिते ते, ते। भ्रूवल्लिवीचिसुभगे मुखकान्तिसिन्धौ कामाक्षि वारिभरपूरणलम्बमाना कालाम्बुवाः सरणिं लभते कटाक्षः मन्दस्मितैर्धवलितामणिकुण्डलांशु सम्पर्कलोहितरुचिस्त्वदपाङ्गधारा कामाक्षि मल्लिकुसुमैर्नवपल्लवैश्च नीलोत्पलैष्टरचितेव विभाति माला कामाक्षि शीतलकृपारसनिर्झराम्भः सम्पर्कपक्ष्मलरुचिस्त्वदपाङ्गमाला वोभिः सदा पुररिपोरभिलक्ष्यमाणा दूर्वाकदम्बकविडम्बनमातनोति हृत्पङ्कजम् मम विकासयतु प्रमुष्टन् उल्लासमुत्पलरुचेस्तमसाम् निरोद्धा दोषानुषङ्गजनताम् जगताम् धुनानः कामाक्षिवीक्षणविलासदिनोदयस्ते चक्षुर्विमोहयति चन्द्रविभूषणस्य कामाक्षि तावककटाक्षतमः प्ररोहः प्रत्यङ्मुखम् तु नयनम् स्निमितम् मुनीना प्राकाश्यमेव नयतीति परम् विचित्रम् कामाक्षिवीक्षणरुचायुधि निर्जितन्ते नीलोत्पलम् निरवशेषगताभिमानम् आगत्य तत्परिसरम् श्रवणावतम् व्याजेन नूनम भयाधनमती